अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। नीत्यायोगस्य अध्यक्षः पुनरपि प्रधानमन्त्री एव स्यात्। राजनाथसिंहम् अमितशाहं शिवराजसिंहं च समेत्य अनेके केन्द्रीयमन्त्रिणः सहयोगिदलनेतारः च आयोगे अवाप्तवन्तः स्थानम्। राज्यपालं विरुध्य अपमानजनकं कथनं न प्रकाशयेत् मुख्यमंत्री ममता बनर्जी। कलकत्तोच्च न्यायालयेन कृतः निर्देशः। राज्यपालः सीवी आनंद इत्यसौ निर्णयस्य स्वागतं कृतवान्। दिल्ल्यां मदिरा नीतिगते प्रवञ्चनाप्रकरणे आरोपिणः अरविन्द केजरीवालस्य याचिकायाम् अद्य उच्चन्यायालये भवेत् वादश्रवणम्। न्यायालये सीबीआई इति केन्द्रीयान्वेषणाभिकरणमासीत् पृष्टम्। श्रीराममन्दिरस्य सुरक्षां निरीक्षितुम् अद्य अयोध्यां प्राप्नुयुः एनएसजी इति विशेषसुरक्षाबलवीराः। नगरस्य सुरक्षाव्यवस्थायाः अपि भवेत् समीक्षणम्। इटली देशे G7 इति सप्तदेशीयसमूहस्य व्यापारमन्त्रिणामुपवेशनस्य आउटरीच इति संवादसत्रे भागं गृह्णीयात् केन्द्रीयमन्त्री पीयूषगोयलः। द्विपक्षीयोपवेशनैः निवेशव्यापारसंवर्धनाय भवेत् चर्चा। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी नीति आयोगस्य पुनर्घटनाय स्वीकृतिं दत्तवान्। सुमन बेरी नीत्यायोगस्य उपाध्यक्षत्वेन नियुक्तः। एतदतिरिक्तं 4 पूर्णकालिकसदस्यानामपि नियुक्तिः तत्र कृता अस्ति। एतेषु डॉक्टर वी.के. सारस्वतः, प्रोफेसर रमेशचन्द्रः, डॉक्टर वी.के. पॉलः, अरविन्दः वीरमानिः च सम्मिलिताः सन्ति। तत्रैव केन्द्रीयमन्त्रिषु राजनाथसिंहः, अमितशाहः, निर्मला सीतारामणः, शिवराजसिंहचौहानः च पदेन सदस्याः घोषिताः। अपरत्र 10 विशिष्टाः आमन्त्रितसदस्याः अपि तत्र निर्मिताः। मदिरा नीति भ्रष्टाचार संबद्धे केन्द्रीयान्वेषणाभिकरणस्य प्रकरणे मुख्यमन्त्रिणः अरविन्द केजरीवालस्य मुक्ति याचिकायाम् अद्य दिल्ल्युच्चन्यायालये वादश्रवणं भवेत्। प्रवर्तननिदेशालय संबद्धे धनशोधन प्रकरणे केजरीवालाय सर्वोच्चन्यायालयेन मुक्तिपरम् आश्वासनं प्रदत्तमस्ति। तत्रैव अधुना केन्द्रीयान्वेषणाभिकरणस्य भ्रष्टाचारनिरोधकाधिनियमप्रकरणे अद्य उच्चन्यायालये वादश्रवणं भवेत्। न्यायमूर्तिः नीना बंसल कृष्णा इत्यसौ अस्य प्रकरणस्य वादश्रवणं कुर्यात्। जम्मूकाश्मीरस्य डोडा जनपदे सुरक्षाबलानाम् आतंकवादिनां च मिथः जाते संघर्षे सेनायाः एकः अधिकारी 3 च वीराः दिवङ्गताः। डोडा जनपदस्य देसास्थलस्य वनक्षेत्रे एषः सैन्यसंघर्षः जातः आसीत्, यत्र सेनायाः 4 वीरभटाः दिवङ्गताः जाताः। जम्मूकाश्मीरस्य आरक्षिबलं, सैन्यबलम् अथ च CRPF इति केन्द्रीयसैन्यारक्षिबलं तत्र क्षेत्रे अन्वीक्षणं कुर्वन्ति। तत्रैव जम्मूकाश्मीरस्य डोडा जनपदे वीरतां गतेभ्यः सैनिकेभ्यः जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा इत्येषः श्रद्धाञ्जलिम् अर्पितवान्। केन्द्रीय गृहमंत्री अमित शाह हरियाणा राज्यस्य महेन्द्रगढ़ जनपदे पिछड़ा वर्ग सम्मान सम्मेलन इति पश्चवर्ती वर्गीयाणां सम्मान सम्मेलने सहभागम् अकरोत्। एतस्मिन् अवसरे हरियाणा राज्यस्य मुख्यमंत्री नयव सिंह सैनी इत्यसौ अपि उपस्थितः आसीत्। अमित शाह तत्र संसूचितवान् यत् क्रीमीलेयर इत्यस्य सीमा 6 लक्षतः 8 लक्षं यावत् कर्तुं निर्णयः अभिस्वीकृतः अस्ति। तत्रैव पञ्चायतसभासु प्रतिशतं 5 आरक्षणं ब समूहे विद्यमानेभ्यः कर्मिभ्यः अपि स्यात् इति। आज नायब सिंह जी ने ये बीसी सम्मेलन में, ओबीसी सम्मेलन में, पिछड़ा वर्ग के सम्मेलन में हमेशा हरियाणा के पिछड़ा वर्ग ने भाजपा को आशीर्वाद दिया है। क्रीमी लेयर की सीमा 6 लाख से बढ़ाकर 8 लाख करने का निर्णय नायब सिंह सैनी भाजपा सरकार ने किया है।
पंचायतों में जो रिजर्वेशन था उसको भी बदलने का फैसला किया है। पंचायत में 8% रिजर्वेशन ग्रुप ए के लिए था, उसके साथ 5% रिजर्वेशन ग्रुप बी के लिए भी आज से शुरू हो जाएगा। उत्तर प्रदेशस्य उपमुख्यमंत्री केशव प्रसाद मौर्यः दिल्ल्यां भाजपादलस्य मुख्यालये भाजपाध्यक्षेण JP नड्डा इत्यनेन सह मिलितवान्। गोष्ठ्याम् उत्तरप्रदेशस्य भाजपादलस्य अध्यक्षः भूपेन्द्र सिंह चौधरी अपि उपस्थितः आसीत्। सूत्रानुसारम् एतस्यां गोष्ठ्याम् उत्तरप्रदेशस्य राजनीतिकविषयेषु चर्चा अभवत्। वस्तुतः उत्तरप्रदेशस्य 10 आसनेषु उपनिर्वाचनमस्ति। VIP इति दलप्रमुखस्य बिहारप्रशासनस्य च पूर्वमन्त्रिणः मुकेश सहनी इत्यस्य पिता जीतन सहनी इत्यसौ हतः। जीतन सहनी इत्यस्य प्राणहत्या तस्य गृहे एव अभवत्। तदीयं विक्षतः शरीरं तत्रैव प्राप्तमासीत्। जीतन सहनी इत्यस्य गृहं दरभंगा इत्यस्य सुपौल बाजार इत्यस्य अफजला पञ्चायत इत्यत्र अस्ति। दरभंगायाः वरिष्ठः आरक्ष्याधीक्षकः गतदिने मृत्योः पुष्टिं कृतवान् आसीत्। मुकेश सहनी इत्यस्य पितुः हननप्रकरणे SIT इति विशिष्टान्वेषणदलं नियुक्तं जातम्। आरक्षिदलं च विविधपक्षान् मनसि निधाय एतस्मिन् प्रकरणे अन्वीक्षणं कुर्वद् अस्ति। दिल्ल्यां दूरसञ्चारमन्त्रालयान्तर्गतं परामर्शसमितेः सदस्यानां गोष्ठी अभवत्। गोष्ठ्यां केन्द्रीयमन्त्री ज्योतिरादित्यः सिन्धिया अवदत् यत् सर्वेषां हितधारकाणां परामर्शः अस्माभिः श्रुतः। भविष्ये प्रधानमन्त्रिणः नेतृत्वे दूरसञ्चारक्षेत्रमपि वयम् अग्रे वर्धयामः। These 6 committees are the backbone of the communications sector in India, and by forging these committees, we hope to take the sector forward, realizing Prime Minister's goal of creating not only an Atmanirbhar Bharat but a telecom superpower within India that will hopefully transcend our boundaries in the days to come. असम राज्यस्य मुख्यमंत्री हिमंता बिश्व शर्मा उक्तवान् यत् लोकसभा निर्वाचनेन एतत् सुनिश्चितम् अभवत् यत् झारखण्डे भाजपादलस्य प्रशासनं भविष्यति। तेन उक्तं राज्ये किमपि अनुचितकार्यं यदि भवति तर्हि दायित्वं तु राज्यप्रशासनस्य एव भवति। मेरा हमेशा से मानना है लोकसभा चुनाव से ही ये पक्का है कि झारखंड में बीजेपी का सरकार बनेगा। आप लोग खाली इंतजार करिए, चुनाव होगा, बीजेपी का मुख्यमंत्री झारखंड में शपथ लेगा। देखिए, मैं इतना ही बोलता हूं कि झारखंड में जहां भी जाता हूं खाली बालू का ही कहानी सुनता हूं। ये तो सबको मानना है, इसमें नया बात क्या है? मैंने तो कोई ऐसा बात नहीं बोला हूं जो आप लोग नहीं जानते हैं। पूरा झारखंड में बालू का ही तो स्मगलिंग चल रहा है। मैंने नहीं बोला किसने किया है, लेकिन पूरा तो झारखंड में बालू का ही स्मगलिंग चल रहा है। क्या मैंने गलत बोला हूं? कौन किया है, कैसे किया है, वो मेरा पता नहीं है, लेकिन प्रदेश में अगर कोई गलत काम होता है उसका मॉरल रिस्पॉन्सिबिलिटी सीएम का खाते में जाते हैं। भारतस्य विदेशमन्त्री S जयशंकरः द्विदिवसीययात्रायै मॉरिशस् देशं प्राप्तवान्। अस्याः यात्रायाः उद्देश्यं भारत मॉरिशस् देशयोः मिथः द्विपक्षीयसम्बन्धानां सुदृढीकरणमस्ति। जयशंकरः उक्तवान् यत् भारतं प्रगत्यै समृद्ध्यर्थं च मॉरिशस् देशस्य समर्थनं निरन्तरं करिष्यति। अत्र हि एकस्मिन् कार्यक्रमे भारतस्य विदेशमन्त्री S जयशंकरः मॉरिशस् देशस्य प्रधानमन्त्रिणा प्रविन्द जगन्नाथेन सह शिक्षा संस्कृति विकास परियोजनादि विषयेषु चर्चां कृतवान्। India is truly proud to be a partner of Mauritius in your journey towards modernity and progress. At our meeting, we discussed various aspects of our bilateral ties, including the development partnership, defense and maritime cooperation, economic and trade ties, and people-to-people linkages. I reiterated India's consistent and continued support to Mauritius
in its quest for progress and prosperity. After all, our ties with Mauritius benefits from 4 Indian priority foreign policy approaches. You are part of our neighborhood first policy. इटली देशे G7 इति सप्तदेशीय समूहस्य व्यापार मन्त्रिणाम् उपवेशनस्य आउटरीच इति संवादसत्रे भागं गृह्णीयात् केन्द्रीयमन्त्री पीयूष गोयलः। द्विपक्षीयोपवेशनैः तत्र निवेश व्यापार संवर्धनाय चर्चा भवेत् इति आकल्यते। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।